अक्षरप्रार्चरप्रियमे धातुमर्चदार्चन्द्रपुत्रका उतपुरन्नदुष्टुवर्चदार्चरप्रार्चदाः आदौ दीपाराधनं च कुर्यात् भूपो दीपनमस्तुभ्यं आत्मज्योतिप्रकाशः यावत् पूजां करिष्यामि तावत्त्वं दुष्पुरो भव। दीपराजाय नमः प्रार्थनापूर्वक नमस्कारां समर्पयामि। दीपमलङ्कृत्य स्वयमलङ्कृतो जुहोति। ओम आचम्य प्राणानाचम्याः केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णुवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शंकराय नमः वासुदेवाय नमः प्रद्युम्नाय नमः रुद्राय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नारदनाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः जगष्टपरब्रह्मणे नमः। उत्तिष्ठन्तु भूतपिशाचाः ये भूमपार्काः ये तेषां विरोधेन पूजा कर्म समारभेत मम उपात्ता समस्तदक्षेद्वारा श्री परमेश्वर प्रतिष्ठा परमेश्वर प्रीत्यर्थं शुभाप्रियार्थं च शुभे शोभने मुहूर्ते अत्र पृथिव्यां जम्बोद्वीपे भरतवर्षे भरतखण्डे विरोहदक्षिणभागे श्रीशैलवायुप्रदेशे कृष्णावेण्याः कृष्णा गोदावर्योः मध्यप्रदेशे अस्मिन् श्री संतान नागेन्द्र समेत अभयांजनेय शिव पंचायत देवालय सन्निधौ अस्मिन् वर्तमान व्यवहारिक चांद्रमानेन पूर्वोक्त संकल्पित प्रकारेण श्रावण मासांगत्वेन लक्ष्मी वासरः अस्याः अद्य करिष्यमाणः श्री अभयांजनेय स्वामी समेत संतान नागदेवता शिव पंचायतन देवालय सन्निधौ अस्मिन् गोत्रोद्भवस्याः कौण्डिन्य गोत्रोद्भवस्याः श्रवण कुमार शर्मा नामधेयस्याः नागज्योति नामधेयस्या नागनिशांत नामधेयस्या नागनिवास नामधेयस्या मम सकुटुम्बस्याः काश्यपति गोत्रोद्भवस्या रामशर्मा नामधेयस्या पद्मा नामधेयस्याः अस्याः शशि नामधेयस्याः नागज्योत्स्ना नामधेयस्या क्षिप्रमेव सत्सन्तान योग्यता सिद्ध्यर्थौ श्रावणमासांगत्वेन लक्ष्मी वासरा लघुन्यासपूर्वक सकृतावर्तन रुद्राभिषेक पूजा किं कर्म करिष्ये। आदौ निर्विघ्नेन प्रथमाप्यर्थं कलशगणाधिपति देवता पूजनं च करिष्ये कलशाराधनं च करिष्ये। कलशे गन्धपुष्पार्चतेरभ्यश्च कलशस्यं के विष्णुः कण्ठे रुद्रस्तमाश्रिताः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षौ दुधागराः सर्वे सप्तद्वीपावसुन्दरः ऋग्वेदो यजुर्वेदः सामवेदो अंगे इत्यदैताः सर्वे कलशां समाश्रिताः। कलशोदकेन पूजाद्रव्याणि सकलसंभारान् सम्प्रोक्ष। ओम आपो वायुं सर्वविश्वा भूतान्याप प्राणावाप पशवापो नवापो मृतवाप सम्राडापो विराडाप स्वराडाप चन्दाकुशापो ज्योतिकुशापो योगुशापो दवाप सर्वा देवता आपो पूर्वो स्वरापो कलशोदकेन पूजाद्रव्याणि सकलसंभारान् सम्प्रोक्ष। तदङ्गा श्री महागणाधिपतये नमः। गणानां त्वा गणपतिं नमामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनश्रुण्वन्नोर्पिस्तेदानं श्री महागणाधिपतये नमः। ध्यात्वा ध्यानं समर्पयामि आवारं समर्पयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि अस्वर्गं समर्पयामि मुखेन आचमनीयं समर्पयामि। ओम भद्रं कर्णे विष्णुयाम देवाः भद्रं पश्येमाच्यप्रयत्राः स्त्रेणैः सुष्ठुवागुं सत्त्वनोभिः विषेम देवैः दंविदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। ओम शान्तिः शान्तिः शान्तिः। ओम लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं दत्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं कर्तुं ब्रह्मासि त्वं साक्षादात्मा नित्यं वरदं वच मे सत्यं वच मे अवत्वं माम् अववक्तारं अवश्रोतारं अवधातारं अवधातारं अवानुचानम् अवशिष्यम् अवपश्चात्तादो अवपुरस्तादो अवोत्तरात्तादो अवदक्षिणात्तादो अवचोर्त्वात्तादो अवाधरात्तादो
सर्वतो मां पाहि पाहि तमन्तात् त्वमागमयस्तं चिन्मयः त्वमानन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दात् त्रियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं तैलेमेष्यति सर्वं जगदिदं तजः प्रत्येते त्वं भूमिरापो नलो निरोर्वः त्वं चत्वार्वाक्पदानि त्वं प्रत्यजातीतः त्वं देहत्रजातीतः त्वं कालत्रजातीतः त्वं मूलाधारे स्थितो नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूतपूर्वं गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः अर्धेन्द्रहितं कालेन वृद्धं एतत्त्वमनस्वरूपं लकारः पूर्वरूपम् अकारः मध्यमरूपम् अनुस्वारस्यान्धरूपं बिन्दुत्तररूपं नारस्सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तः प्रचोदयात् एकदन्तहस्तं बिभ्राणं पाशमङ्कुशम् अभयं वरदं हस्तेर्दानं मूषकध्वजं रक्तं लम्बोदरं सोत्पतिकृतं रक्तपादं रक्तगन्धान्विताङ्गं रक्तपुष्पे सुबोधं भक्तान् कम्पिनं देवं जगत्कारमत्सदम् आविर्भूतदुष्टासुते प्रजापरम् एवं ध्याययोगे योगिनामरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते हस्तलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्री शांति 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 श्री महागणाधिपतये नमः ओम नमो भगवते रुद्राय ओम नमो नमस्ते रुद्रमन्योदोदेशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यां तते नमः या देवश्रुतमायुं विभोवदेतनोः शिवा सर्व्याया तर्दयानवर्तनुया या ते रुद्र शिवा धर्मवरघोरापापकाशिने कयानस्तुवासन्तवयागृहन्ताभिजागजेः यामजन्गिरन्धात्ते विभृतवे शिवांगृतदांकुरमायगुं प्रसंजगतो शिवेन दुदात्ताग्रसाच्चावदामते यथा नस्तरजगदेक्षुमो सुमनासतो अभ्यवोर्भक्ता प्रथमो दैव्योऽभिषको अहेकुश्च सर्वाञ्जम्बयन्तर्वाच्चयावधान्यः अधविस्ताम्रो अर्णतभभ्रस्तु मङ्गलः हे चेमागो रुद्रावधवृक्षसुधात्तहस्तजोभि शाकमेणीमहे अधव्यवधप्रदेग्रीवव्रयुतः उदयनं गोपालचन्दनसन्मतहार्यः उदयनं विश्वाभूतानुदुष्टोमृजातनः नमोऽस्तु नीलग्रीवाय सहस्राख्याय अथो ये सतत्वामहन्तेभ्यो कर्णमः प्रपञ्चधन्वनस्तम्भयोरात्तु जोर्जां याच्च देहतेजवपराता भगवोप अवतत्यनस्तकं सहस्राक्षते निषेधशिल्यानामुखाशुभोनस्मनाभव विद्यन्द्रक्वर्धनविशल्योभानभागमुता अनेशन्नश्चेशव आवरस्तनजङ्गतेः याते हेतुमे दृष्टमहस्ते भूदेतनोः त्र्यास्मान् विश्वतस्मैक्वयावृद्भुजा नमस्ते हस्ताय धायानाथताय दुष्टवे उभाभ्यां तते नमो बाहुभ्यां तव धन्वने परदेतनो हिरस्मान् वृणक्तु विश्वतः आथोय ईशतस्तवारे अस्मदे हितो नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय वृक्षेभ्योर्गेशेभ्यः वर्मस्तस्मिन्द्राय त्रिशेमदेवधेनामदये नमो नमो विभुषाव्याधनेन्द्रानामदये नमो नमो हरिकेशाय विग्रहे पुष्ठानामदये नमो भवते इत्येकदामदये नमो रुद्राय तथामये क्षेत्रानामदये नमो सूताय हन्त्यायनामदये नमो रोहिताय स्थापतये वृक्षानामदये नमो नमो मन्त्रणे वाजाय वृक्षानामदये नमो नमो भवते वारिवस्कृताय उदयनामदये नमो नमो उच्चैर्घोषाय क्रन्दे देवतेनामदये नमो नमो कृष्णगीताय धावते रत्नामदये नमः नमस्तहमानाय व्याधने नामपतये नमो नमः ककुभाञ्जगिने तेन नामपतये नमो नमः जगिने ईशतिमते तस्करा नामपतये नमो नमो वन्तते प्रवन्तते स्थायुनामपतये नमो नमः देवे प्रतरायारण्या नामपतये नमो नमः श्रीगाभ्यो दिगागमुद्भ्यामपतये नमो नमः द्वानकन्दरपुष्पकुन्ता नामपतये नमो नमः स्तेतने गिरिजराय गुणञ्चा नामपतये नमो नमः यजमद्भ्यो
धनभावेभ्यश्च भो नमो नमः धनवानेभ्यः प्रतिदधानेभ्यश्च भो नमो नमः आयच्छभ्यः विसर्जद्भ्यश्च भो नमो नमः अस्यभ्यो विद्यद्भ्यश्च भो नमो नमः आदिनेभ्यस्यानेभ्यश्च भो नमो नमः सुभद्भ्यो जाग्रद्भ्यश्च भो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च भो नमो नमः स्वभावद्भ्यश्च भो नमो नमः स्वेभ्यो स्वपदेभ्यश्च भो नमः नमः व्याधिनेभ्यो विद्यन्तेभ्यश्च भो नमो नमः गणाभ्यस्तमहतेभ्यश्च भो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यश्च भो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च भो नमो नमः गणेभ्यो गणपतिभ्यश्च भो नमो नमः वरूपेभ्यो स्वरूपेभ्यश्च भो नमो नमः महद्भ्यः शुलकेभ्यश्च भो नमो नमः हृदेभ्यो हृदयेभ्यश्च भो नमो नमः हृदयेभ्यो रथपतिभ्यश्च भो नमो नमः स्थिराभ्यश्च भो नमो नमः कर्तृभ्यः संग्रहेभ्यश्च भो नमो नमः तक्षभ्यो रथकारेभ्यश्च भो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च भो नमो नमः पिण्डस्थेभ्यो जानेभ्यश्च भो नमो नमः ईश्वरभ्यो तन्मगभ्यश्च भो नमो नमः गृहेभ्यश्च भो नमो नमः अश्वभ्यश्च भो नमः नमो भवाय च रुद्राय नमः शर्वाय च पशुपतये नमो नीलग्रीवाय च सिद्धिकण्ठाय नमः कवर्धने च व्यक्तिकेशाय नमः सहस्राक्षाय च शतधन्वने नमो गिरिशाय दुष्टाय नमो वीरस्तमाय च उदय नमो हरस्वाय च वामनाय नमो घाते च वरदे च नमो बुद्धाय च समृद्धने नमो अग्रयाय प्रथमाय नमः आश्वेजाय नमः शिवजाय च शिभ्याय नमः ऊर्जाय च स्पन्याय नमः स्वदत्याय द्वेप्याय च नमो ज्येष्ठाय निष्ठाय नमः पूर्वजाय च परजाय नमो मध्यमाय च कल्पाय नमो जगन्याय मध्याय नमः स्तोभ्याय च प्रधर्याय नमो याम्याय क्षेम्याय नमः उर्वरयाय कल्याय नमः श्लोक्याय च वसान्याय नमो वन्याय कक्षाय नमः शिवाय च शिवाय नमः आर्तेनाय च हृदयाय नमः सूराय च वभिन्धरे नमो भर्मणे च रोदरे नमो भिर्मणे च